अस्माकं भारतवर्षे प्रतिवर्षं बहूनि पर्वाणि मान्यन्ते। तेषु पर्वेषु दीपावलिः हिन्दूनां पवित्रं पर्वम् अस्ति। दीपावली इत्युक्ते दीपानां आवलिः। अयम् उत्सवः कार्तिकमासस्य अमावास्यायां भवति। कार्तिकमासस्य कृष्णपक्षस्य त्रयोदशीतः आरभ्य कार्तिकशुद्धद्वितीयापर्यन्तं पञ्चदिनानि यावत् आचर्यते एतत् पर्वः। सायंकाले सर्वे जनाः दीपानां मालाः प्रज्वालयन्ति। दीपानां प्रकाशः अंधकारं अपनयति। इदं कथ्यते यत् अस्मिन् दिने एव श्रीरामः रावणादि राक्षसान् निहत्य सीतया लक्ष्मणेन च सह चतुर्दशवर्षाणां वनवासं समाप्य अयोध्यां प्रत्यागच्छन्। तदा अयोध्यावासिनः प्रसन्नो भूत्वा स्वगृहेषु राजमार्गेषु च दीपकान् प्रज्वालयन्। जनश्रुत्यनुसारेण अस्मिन् एव दिने समुद्रमन्थने लक्ष्मी प्रकटिता अभवत्। सायंकाले सर्वे जनाः दीपानां मालाः प्रज्वालयन्ति। दीपानां प्रकाशः अंधकारं अपनयति। एतत् पर्वावसरे गृहे देवालये आश्रमे मठे नदीतीरे समुद्रतीरे एवं सर्वत्रापि दीपान् प्रज्वालयन्ति। प्रतिगृहं पुरतः आकाशदीपः प्रज्वाल्यते। दीपानां प्रकाशेन सह स्फोटकानाम् अपि प्रकाशः भवति। पुरुषाः स्त्रियः बालकाः बालिकाः च नूतनानि वस्त्राणि धारयन्ति। आपणानां च शोभां द्रष्टुं गच्छन्ति। रात्रौ जनाः लक्ष्मीपूजनं कुर्वन्ति, मिष्टान्नानि च भक्षयन्ति। सर्वे जनाः स्वगृहाणि स्वच्छानि कुर्वन्ति, सुधया लिम्बन्ति, सुन्दरैः च चित्रैः भूषयन्ति। ते स्वमित्रेभ्यः बन्धुभ्यः च मिष्टान्नानि प्रेषयन्ति। बालकाः बालिकाः च क्रीडनकानां मिष्टान्नानां स्फोटकपदार्थानां च क्रयणं कुर्वन्ति। अस्मिन् दिवसे सर्वेषु विद्यालयेषु कार्यालयेषु च अवकाशः भवति। भारतीयाः इमम् उत्सवं प्रतिवर्षं सोल्लासं समायोजयन्ति। एवं सर्वरीत्या अपि एतत् पर्वः दीपमयं भवति। अस्य पर्वणः दीपालिका दीपोत्सवः सुखरात्रिः सुखसुप्तिका यक्षरात्रिः कौमुदीमहोत्सवः इत्यादीनि नामानि अपि सन्ति। अस्मिन्नवसरे न केवलं देवेभ्यः अपि तु मनुष्येभ्यः प्राणिभ्यः अपि दीपारतिं कुर्वन्ति।